साईनाथ महाराज की जय। ओम श्री महागणाधिपते नमः। श्रीमात्रे नमः। देव महालक्ष्मी महाविष्णु ब्रह्म विष्णु महेश सरस्वती। ओम नमः शंभवाय च मयोभवाय च नमः। शंकराय च मयस्कराय च नमः। शिवाय च शिवतराय च नागेन्द्रहाराय त्रिलोचनाय भस्मांगरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा। गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ गुरवे नमः। प्रातः पूजनार्थे गन्धाक्षरपुष्पैः सम्पूज्यो अधूपः वनस्पते रसोद्भूतो गन्धाद्यो गन्धमुत्तमः। आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपं समर्पयामि। साज्यं च वरदसंयुक्तं बन्धिना योजितं मया। दीपं गृहाण देवेश त्रैलोक्योतिमिरावह। दीपं समर्पयामि। धूपदीपान्तरेण उपहारनैवेद्यं निवेदयामि। चतुरस्रमण्डलं कृतवां तदुपरि नैवेद्यपात्रं निधाय गायत्री मन्त्रेण पात्रान् प्रोक्षयेतो। धेनवाः अमृते कृत्यो सत्यन्दवरदेन परिषिञ्चामि। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोदवर्तनार्थे चन्दनं समर्पयामि। तथा च मङ्गलनीराञ्जनदीपं दर्शयामि। शिर्डी माझे पंढरपूर साई बाबा रे मावर, बाबा रे मावर, साई बाबा रे मावर। शुद्ध भक्त चंद्रभागा भाऊ पुंडलिक जागा, पुंडलिक जागा, भाऊ पुंडलिक जागा। याहो याहो अवघे जन करू बाबांचे वंदन, साईंचे वंदन करू बाबांचे वंदन। गण म्हणे बाबा साये जाव पाव माझे आये, पाव माझे आये, लाव पाव माझे।